ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अच्सन्धिप्रकरणे भवामः। अस्य अच्सन्धिप्रकरणस्यापि तत्र प्रकृतिभावः इत्याख्यः विचारः अस्माभिः क्रियमाणः वर्तते। तत्र पञ्चषष्ठः पाठः अथवा पञ्चषष्टितमः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तस्मिन् पाठे सर्वादौ अस्माभिः सूत्रं पठितम् ओत् इति। तस्य सूत्रस्य अर्थः तत्र अस्माभिः ज्ञातः। यत् ओदन्तः निपातः प्रगृह्यः स्यात्, नाम प्रगृह्यसंज्ञकः स्यात् इति। ततः तत्र उदाहरणम् अहो ईशाः इति साधितं। तत्र प्रगृह्यसंज्ञा अपि साधिता, प्रगृह्याश्रितः प्रकृतिभावः अपि साधितः। ततः परं सूत्रं पठितं सम्बुद्धौ शाकल्यस्य तावनार्षे इति। तस्य च अर्थः एवं ज्ञातः। सम्बुद्धिनिमित्तकः ओकारः वा अर्थात् विकल्पेन प्रगृह्यः अवैदिकः इतौ परे, नाम विकल्पेन प्रगृह्यसंज्ञकः भवति इत्यर्थः। विष्णु इति, विषण इति, विष्णुविति इति क्रमशः उदाहरणत्रयं तत्र साधितम्। अवैदिके इति शब्दे परत एव एषा व्यवस्था इति कृत्वा ब्रह्मबन्धवित्यब्रवीत् इति छान्दसे इति शब्दे परतः तु तत्र प्रगृह्यसंज्ञा न भवति ओदन्तस्य ब्रह्मबन्धो इत्यस्य इति। तत्र एतदर्थमेव अनार्षे इति पदनिवेशः सूत्रे कृतः। ततः परम् अस्माभिः अग्रिमं सूत्रं पठितम् ऊञः इति। ऊञः इतौ परे तत्र विकल्पेन प्रगृह्यसंज्ञा भवति इति पठितम्। उ इति विति इति उदाहरणद्वयं साधितं। ततः ऊ इति सूत्रमारब्धम्। तत्र उञः इतौ दीर्घः अनुनासिकः प्रगृह्यश्च ऊ इत्ययमादेशः विकल्पेन स्यात् इति उच्यते। ऊ इति उ इति इति ऊ इति विति इति उदाहरणद्वयम् अत्रापि सिद्ध्यति। एवञ्च आहत्य ऊञः इत्यनेन सूत्रेण ऊ इत्यनेन च सूत्रेण त्रीणि उदाहरणानि लभ्यन्ते। उ इति, ऊ इति, विति इति च। तदेतत् सर्वमपि अस्माभिः सविस्तरं पठितं। ततः परं सूत्रम् अस्माभिः आरब्धं तत्र मय उञो वो वा इति। तत्र मयः परस्य उञः वः अर्थात् व इति वकारादेशः भवति, नाम व इति व्यञ्जनं यद् वर्तते तत्र अकारः उच्चारणार्थः इत्युक्तमेव। वा अर्थात् विकल्पेन स्यात् अचि परतः, नाम अच यदा परतः भवति तदा इति एतावान् विषयः तत्र गतपाठे अस्माभिः पठितः। तदधुना अस्य प्रकरणस्य तत्र प्रकृतिभावसहितस्य अच्सन्धिप्रकरणस्य अथवा अच्सन्धौ प्रकृतिभावे आहत्य तत्र षट्षष्टः पाठः अथवा षट्षष्टितमः पाठः अधुना आरब्धः भवति इति।
तत्र वयं गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिम् एवं पठितवन्तः। गमो ह्रस्वादचि इत्यतः अचीत्यनुवर्तते तदाह मयः परस्येत्यादिना ये तत्सर्वमपि अस्माभिः पठितम्। इदानीम् उदाहरणेषु प्रवृत्तिस्तत्र अस्ति कर्तव्या। तत्र कथयति किं कथयति चेत् किम् उक्तम् इति। ततः पूर्वं मूले तु उदाहरणं भिन्नमेव साधितं। किमु उक्तं नाम स्थितिः भवति का, किम् उक्तम्। अत्र उ इति यः वर्तते सः निपातः वर्तते। सः च निपातः केषु केषु अर्थेषु उपयुज्यते इति अस्माभिः पूर्वं पठितमेव। अतः तत्र किम् उक्तम् इत्यत्र उ इत्यस्य उ इति यः निपातः वर्तते तस्य प्रगृह्यसंज्ञा तु भवत्येव खलु। केन निपात एका जनान् इत्यनेन कुतः प्रगृह्यसंज्ञा भवति। यतः एकाच् निपात्सः ततः परतः अच् अस्ति उक्तम् इति। अतः प्रकृतिभावः अपि भवत्येव। परन्तु अयं प्रकृतिभावः तत्र नित्यतया न भवितुं शक्नोति। यतोहि अत्र पक्षे अन्यः अपि प्रयोगः साधनीयः वर्तते। नाम यस्मिन् पक्षे मय उयो वो वा इत्यनेन सूत्रेण अस्य उ इत्यस्य वकारादेशः न विधीयते तस्मिन् पक्षे तु नित्यतया प्रकृतिभावः इति वक्तुं शक्यते। परन्तु अभिप्रायः एषः किमु उक्तम् इत्येव प्रयोगः भवति इति तु नास्ति। किमु उक्तम् इत्यपि प्रयोगः वर्तते इति। स च प्रयोगः मय उयो वा इति सूत्रस्य प्रवृत्त्या सिद्ध्यति। तत्र कथयति व्याख्याता। किं कथयति तत् पश्यन्तु। किमु उक्तम् इति स्थिते मकारात् उकारस्य एवं खलु। मकारात् परतः विद्यमानः यः उकारः तस्य उञः नाम उकाररूपः यः उञ् तस्य इत्यर्थः। निपात एका जनान् इत्यनन्तरमेव मय उयो वा इति पठितव्यम्। नैव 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 अहम् अग्रिमपङ्क्तौ प्रविष्टः क्षन्तव्यः। पुनः वदामि। किमु उक्तम् इति स्थिते मकारात् उकारस्य उञः निपात एका जनाङ् इति नित्यं प्रगृह्यत्वात् प्रकृतिभावात् यणभावे प्राप्ते वत्ववचनम् इति। एवं मानवः नाम मय उयो वो वा इत्यनेन तु नित्यः एव प्रकृतिभावः भवति। संशयः एव नास्ति। क्षन्तव्यः निपात एका जना इत्यनेन सूत्रेण तु प्रगृह्यसंज्ञा नित्यतयैव भवति इति खलु। नित्यं प्रगृह्यत्वात् प्रकृतिभावोऽपि भवत्येव। केन प्लुत प्रगृह्य अजिनित्यं प्रकृतिभावः यदि क्रियते तर्हि अस्य किमु इत्यत्र विद्यमानस्य उकारस्य यण् भवितुं नार्हति। यतः सन्धिकार्यबाधानार्थं खलु प्रकृतिभावः क्रियते। निर्विकाररूपेण अवस्थानं प्रकृतिभावः नाम तत्र कश्चन नाम किञ्चन सन्ध्यादिकार्यं न भवति। पूर्वोत्तरपदयोः वर्तेते यौ स्वरौ तयोः यत्किमपि परिवर्तनं न भवति इति अस्माभिः विस्तरेण पठितमेव वर्तते। तर्हि अत्रापि निपात एका जनाङ् इत्यनेन किमु उक्तम् इत्यत्र
प्रगृह्यसंज्ञा प्रगृह्याश्रितश्च प्रकृतिभावः। तस्मात् तत्र यण् कार्यं न प्रवर्तते इत्येतदर्थं मयं वो वा इति सूत्रम् आरभ्यते इति कथयति। नाम निपातेकादनादिति प्रगृह्यत्वात् प्रकृतिभावात् यणाभावे प्राप्ते वचनमिदं। नाम यण् अत्र नैव प्राप्यते, अतः इदं वचनम् उच्यते इत्यर्थः। किं मयं वो वा। सम्यक्। तर्हि किम् उक्तमिति उदाहरणं सिद्ध्यत्येव खलु। किम् उ उक्तम्, उ इत्यस्य स्थाने वकारः केन मयं वो वा विकल्पेन भवति स च। अतः किं व उक्तं किं वुक्तम् इति रूपं सिद्धं भवति। एवं खलु। इदं वत्वं यस्मिन् पक्षे न भवति तस्मिन् पक्षे तु प्रकृतिभावस्तु अस्ति एव, प्रकृतिभावः भवत्येव, तत्र क्लेशः एव नास्ति। एवं वा न वा। सम्यक्। अग्रे कथयति व्याख्याता। ननु तर्हि इको यणचि इत्यनन्तरमेव मय उयों वो वा इति पठितव्यं। वग्रहणाभावेन लाघवात् इति। मय उयों वो वा इति न, मय उयों वा इति पठनीयं। पूर्वपक्षी कथयति, भोः किमर्थं तत्र त्रिपाद्याम् इदं सूत्रं पठितम्। इको यणचि इत्यत्रैव गत्वा षष्ठाध्याये यणसन्धिप्रपञ्चे इको यणचि एतद् सूत्रानन्तरं सूत्रमेतावदेव पठनीयं। किं मय उयों वा, नाम मयः परस्य उञः विकल्पेन यण् भवति इत्यर्थः। अतः किम् उ उक्तम् इत्यत्र किम् इत्यत्र मकारः अन्त्यः मयि प्रत्याहारस्थः अस्ति एव खलु। तस्मात् परतः एषः उ अस्य स्थाने विकल्पेन यण् व भविष्यति। किं व उक्तम् इति एकं रूपम्, यणः अभावपक्षे किमु उक्तम् इति सेत्स्यति एव खलु। अतः तत्रैव पठनीयम्। वग्रहणाभावेन लाघवा, तर्हि पृथक्तया अस्य उ इत्यस्य स्थाने व इति आदेशः कर्तव्यः इति नास्ति, लाघवं भवति। वृथा एते त्रिपाद्यां पठित्वा वकारविधानरूपं गौरवम् अत्र नैव कर्तव्यम् इत्युच्यते। एवं खलु। अतः लाघवेन कार्यं साधनीयं। किमर्थम् एतद् गौरवं तत्र सूत्रकारेण आचरितम्। अग्रे कथयति, त्रिपाद्यां पाठे वग्रहणस्यापि कर्तव्यत्वेन गौरवत्वात् इत्यतः। नाम तदेव त्रिपाद्यां भवन्तः पृथक्तया एतत् सूत्रं पठन्तः सन्ति, तत्रापि सूत्रं पठित्वा एतेन अस्य उञः स्थाने वत्वविधानं क्रियमाणं वर्तते। एतत् सर्वं गुरुभूतं कार्यम्, अर्थात् गौरवं कार्यं किमर्थं कर्तव्यम् इति। एवं खलु। तर्हि पूर्वपक्षिणः इदं मतं, परन्तु इदं मतम् अयुक्तं। कुतः अयुक्तं तद् अचिरेणैव ज्ञास्यते। कथयति अग्रे, वत्वस्येति मूले उक्तं वत्वस्य असिद्धत्वान्नानुस्वारः। आदौ अस्याः एव पङ्क्तेः विषये कथयामि। किमु उक्तम् इत्यत्र मयः परस्य उञः वकारादेशः केन कृतः। मय उञो वो वा। कुत्र अस्ति इदं सूत्रं। त्रिपाद्यामपि अवधानेन अस्य स्थानं द्रष्टव्यं कुत्र वर्तते इति चेत् अष्टमाध्यायस्य तृतीयपादस्य 33 इदं सूत्रं भवति। सम्यक्। तर्हि अत्र तेन वत्वं विधीयते। का स्थितिः जाता। किं व उक्तम्, एवं खलु। इदानीम् अग्रे एकं सूत्रं पठिष्यते, मोनुस्वारः। तत्तेन किमुच्यते।
मान्तस्य पदस्य अनुस्वारः स्यात् हलि। मान्तं पदं किं वर्तते? किं। ततः परतः हल् कः इति चेत् उ स्थाने आगतः यः वा सः हल्, एवं किल? तस्मिन् परतः नाम मोनुस्वारः इत्यस्य कृते यद्यद् अपेक्ष्यते तत्तत् सर्वम् अस्ति इति सद्यः दृष्ट्वा भाति। ओह, अत्र तु वकारः अग्रे अस्ति, ततः पूर्वं मकारः अस्ति, अतः अस्य स्थाने अनुस्वारः भवेत् खलु इति चेत् अत्र अनुस्वारो न भवति। कुतः? वत्वस्य असिद्धत्वात् नानुस्वारः। कुतः सिद्धत्वं? पूर्वत्र सिद्धं। किमुच्यते? त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य सिद्धत्वम् इत्युच्यते। सपादसप्ताध्यायीं प्रति त्रिपादी तु असिद्धा एव, अङ्गीकुर्मः, अस्ति एव, परन्तु तत्र उक्तम्, अस्माभिः पठितं संज्ञाप्रकरणे विस्तरेण। किं पठितं? त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य सिद्धत्वम् इत्युच्यते। पूर्वशास्त्रं किम् इति चेत् भवतां पुरतः अष्टाध्यायी अस्ति, भवन्तः अष्टाध्याय्यां पश्यन्तः सन्ति। तत्र तस्मिन्नेव पादे यत्र मयोयो वा इति पठितं, त्रयोविंशं सूत्रं, 23rd सूत्रसङ्ख्या 23, त्रयोविंशं सूत्रं भवति मोनुस्वारः इति। एवं खलु? ततः परतः एव, ततः 9 वा 10 वा सूत्राणि विहाय अग्रे भवति मयोयो वो वा। मोनुस्वारः इति सूत्रदृष्टौ ततः परं विद्यमानं सूत्रजालमेव नास्ति, किमपि नास्ति। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धं, परं सर्वमपि असिद्धं तत्र, एवं वा न वा? तर्हि मयोयो वो वा इत्यपि नास्ति तस्य दृष्टौ। एवं तर्हि मोनुस्वारः इति सूत्रदृष्टौ यदि मयोयो वो वा इत्यपि सूत्रं नास्ति, तर्हि तेन विहितं वत्वम् अर्थात् वकारादेशोऽपि तन्मते तद्दृष्टौ नास्ति। तर्हि मोनुस्वारः इति सूत्रस्य दृष्टौ का स्थितिः अस्ति? किम् उ इत्येतावती एव स्थितिः वर्तते। ज्ञायते वा न वा? मय उ, क्षन्तव्य, किम् उ उक्तम् इत्येव वर्तते। सम्यक्। अतः मान्तं पदं तु अस्ति किम् इति, परन्तु ततः परम् इदानीं हल् न लभ्यते। कुतः? असिद्धत्वात् वकारादेशः एव न सम्पन्नः अस्ति मोनुस्वारः इत्यस्य दृष्टौ। तस्य दृष्टौ तु परतः निपातः एव वर्तते उ इति, अतः अस्य मकारस्य अनुस्वारो न भवति। अतः किं वुक्तम् इति अनुस्वारयुक्तं रूपम् अनिष्टं रूपं रूपद्वयमेव भवति, द्वे एव रूपे अत्र। किम् उक्तम् इत्येकं, किं वुक्तम् इति चापरम्। सम्यक्। एवञ्च एवं रीत्या अत्र अस्माभिः तत्र अनुस्वारस्य प्रवृत्तिः न शङ्कनीया। आम्, विषयः आरब्धः आसीत् पूर्वपक्षिणः आक्षेपात्। तेन किम् उक्तं? भोः, मय उञः वा इति इको यणचेदनन्तरमेव सूत्रं पठन्तु, लाघवं भवति। सत्यं लाघवं भवति, परन्तु किं उक्तमिति इष्टं रूपं नैव लप्स्यते भोः। कुतः? यतः यणि सति नाम ऊस्थाने वकारे सति मान्तं पदं यद्वर्तते तस्मात् परतः व तत्र सिद्धः वर्तते मोनुस्वारः इत्यस्य दृष्टौ। यथा त्रिपादीं प्रति सपादसप्ताध्यायी असिद्धः, न तु सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धः। सपादसप्ताध्यायीं प्रति सर्वं सिद्धम्, अत एव अ इति सूत्रस्य दृष्टौ सर्वम् अस्ति, परन्तु अ इति सूत्रं कस्यापि दृष्टौ नास्ति इति पूर्वं पठितमासीत् खलु। तद्वदत्रापि। अतः प्रकृते
भवता युक्तिः या प्रदर्शिता अत्र सा न समीचीना। अतः सूत्रकारस्य वचने चिन्तनं करोतु। तेन अतीव विचिन्त्य प्रयोगान् दृष्ट्वैव किम् उक्तं किमु उक्तम् इति प्रयोगद्वयमेव अपेक्षितम्। न तु दीर्घसन्धियुक्तं किमूक्तम् इति, अथवा न च अनुस्वारयुक्तं किं उक्तम् इति वा प्रयोगः अभिशिष्टः। प्रयोगौ उञः पक्षे द्वौ एव अपेक्षितौ। किमु उक्तम् इति असन्धियुक्तम् अथवा वत्वयुक्तं किम् उक्तम् इति। एतदर्थम् इदं सूत्रं यत्र पठितं यथा पठितं यच्च एतेन विहितं तत्सर्वमपि सूत्रकारेण अतीव विचिन्त्य पठितम् अस्ति भोः इति उच्यते। तदेव अग्रे कथयन्नस्ति व्याख्याता। यदि षष्ठस्य प्रथमे पादे इको यणचि इत्यत्र एव मयौञः यणादेशविकल्पः विधीयेत तर्हि किम् उक्तम् इत्यत्र मोनुस्वारः इति मकारस्य वकारे परे अनुस्वारः स्यात्। तदिदं सर्वं व्याख्यातम्। त्रिपाद्यां वत्वविधौ तु तस्य असिद्धत्वान् नानुस्वारः, नाम वत्वं सिद्धमेव नास्ति, मौनुस्वारः इति न जानाति एव तत् इत्यपि व्याख्यातम्। त्रिपाद्याम् अनुस्वारविध्यपेक्षया, नाम अनुस्वारविधिः कः, मौनुस्वारः इति, तदपेक्षया वत्वविधेः परत्वादिति भावः। नाम वत्वविधिः यः वर्तते सः वत्वविधिः परतः वर्तते इत्यर्थः। एवं किल, ज्ञायते किल। एवञ्च एतावान् विशेषः मय उयो वो वा इति सूत्रे भवति। समीचीनं भवतु। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। पुनः तत्र निपातसम्बद्धम् इदं विधानमासीत्। अतः ग्रन्थकारः अष्टमाध्यायं गत्वा किञ्चित् प्रविष्टवान्। यद्यपि अस्माकं तु प्रसङ्गः भिन्नः एव प्रचलति। कः? तत्र प्रगृह्यसंज्ञायाः, एवं खलु। तत्र प्रगृह्यसंज्ञा सम्बन्धात् मध्ये निपाताः चर्चिताः। निपातसम्बन्धाच्च उञ इति निपातसम्बद्धम् इदं सूत्रम् अष्टमाध्यायस्थम् अत्र चर्चितम् इति परस्परं सम्बन्धः अपि ज्ञातव्यः। किमर्थम् अष्टाध्याय्याः तत्र विद्यमानं सूत्रम् अत्र आगत्य पठनीयं वर्तते, तत्र कः अन्तःसम्बन्धः इति सर्वमपि अध्येतरा जागरूकतया बुद्धौ आलोडनीयम्। अष्टाध्याय्यामपि बुद्धिः कर्तव्या, कौमुद्यामपि। तेन विषयः पूर्णतां याति। नाम कस्य पूर्णताम्? अवगमनस्य पूर्णतां याति इत्यर्थः भवतु। अस्तु, अग्रिमं सूत्रं तत्र भवति ईदूतौ, क्षन्तव्यः, ईदूतौ च सप्तम्यर्थे इति। सूत्रे पदपरिचयं प्राप्स्यामः। अदौ प्रथमं पदं भवति ईदूतौ इति। तत्र प्रथमा विभक्तिः द्विवचनं च भवति। ततः अग्रिमं पदं भवति च इति अव्ययपदं भवति। सप्तम्यर्थे इति, सप्तम्यर्थ इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति। सम्यक् विग्रहं पश्यामः। ईत् च ऊत् च अथवा ईच्च ऊच्च, ईदूतौ। सम्यक् इतरेतरयोगद्वन्द्वसमासः अत्र वर्तते। तत्र सप्तम्याः अर्थः सप्तम्यर्थः इति षष्ठी तत्पुरुषसमासः भवति। अन्योपि विशेषः अत्र वक्ष्यते। भवतु, किम् अनुवर्तते इति चेत् ईदूदे द्विवचनं प्रगृह्यम् इत्यस्मात् सूत्रात् प्रगृह्यम् इत्यनुवर्तते। अस्तु,
व्याख्याता किं कथयति तत् पश्यामः। कथयति प्रगृह्यम् इत्यनुवर्तते, तदस्माभिरपि उक्तमेव। अग्रे कथयति तच्च द्विवचनान्ततया विपरिणम्यते। नाम ईदूतौ प्रगृह्यौ भवतः इति अर्थः अपेक्षितः। तमेव अर्थं ग्रन्थकारः प्रकारान्तरेण वाक्यान्तरेण कथयिष्यति। विवक्षा तु एषा एव वर्तते। अग्रे कथयति शब्दस्वरूपस्य विशेष्यत्वात् तदन्तविधिः इति। नाम शब्दस्वरूपं किमपि तद्विशेष्यम् अध्याहार्यम्। अत्र विशेषणं किं नाम कीदृशम्? ईत् इति विशेषणं तस्य वर्तते, अथवा ऊत् इति विशेषणं तस्य वर्तते। अतः विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इति येन विधिस्तदन्तस्य इति सूत्रपठनवेलायाम् अस्माभिः ज्ञातम्। अतः अर्थः अत्र उपस्थितः भवति। कः अर्थः? ईदूदन्तम् इति वक्ष्यते। नाम सूत्रार्थं पश्यन्तु। तत्र सप्तम्यर्थे पर्यवसन्नम् ईदूदन्तं प्रगृह्यं स्यात्। नाम ईदूदन्तम् इति अर्थः लब्धः एतावता। सप्तम्यर्थे पर्यवसन्नम् इत्यादि सर्वम् एतस्य अर्थः कः अथवा कुतः अयम् अर्थः लब्धः इति सर्वं द्रक्ष्यते अस्माभिः। अग्रे विवरणेन ज्ञास्यते। कथयति ईदूतौ च सप्तम्यौ इति सिद्धे। नाम किमर्थम् अर्थग्रहणं कृतं सूत्रे? यद्यपि तत्र महान् विचारः अस्ति अग्रेपि, परन्तु तत्र कथयति ईदूतौ च सप्तम्यौ इत्येव सिद्धे अर्थग्रहणात् यत्र सप्तम्याः लुकि। नाम अर्थग्रहणसामर्थ्यात् अत्र कः अर्थः अपेक्षितः इति चेत् तद् कथयति। नाम यत्र सप्तम्याः लुकि नाम सप्तम्याः विभक्तेः यत्र लुक् जातः भवति तत्र यः शिष्यते सः लुप्यमानार्थः विधायि इति न्यायेन एकः न्यायः वर्तते। यः शिष्यते नाम लोपाद्यनन्तरं यः शिष्यते सः अवशिष्टः भागः अथवा शिष्टः भागः यः लुप्तः भवति तस्य अर्थस्य अभिधायकः भवति। नाम तस्य अर्थस्य अभिधायी, तस्य अर्थस्य परिचायकः भवति। कः? यः शिष्यते। तर्हि चिन्तयन्तु, क्वचित् सप्तमी लुप्ता। सप्तमी लुप्ता चेत् किम् अवशिष्यते? मूलप्रातिपदिकं खलु अवशिष्यते। तर्हि मूलप्रातिपदिकं यद् भवति तद् मूलप्रातिपदिकमेव लुप्तायाः सप्तम्याः अर्थपरिचायकः भवति। तद् उदाहरणे इतोपि स्पष्टीभविष्यति। सद्यः किं किम् अत्र उच्यमानं वर्तते, कथं कथम् अर्थः निर्मीयमाणः वर्तते सूत्रस्य, तत्र काः युक्तयः, ताः युक्तीः भवन्तः पठन्तु, शृण्वन्तु, बुद्धौ च स्थापयितुं यत्नं कुर्वन्तु। सम्यक् इति न्यायेन कथयति प्रकृतेरेव सप्तम्यर्थे पर्यवसानं। नाम प्रकृतिः नाम यत्र सप्तम्याः लुक् जातः किम् अवशिष्टं? प्रकृतिमात्रः भागः अवशिष्टः। अतः तत्र कथ्यते प्रकृतेः एव सप्तम्यर्थे पर्यवसानं। पर्यवसानं नाम स्थिरम् अथवा स्थितं। तथा विधत्वम् ईदूदन्तयोः गम्यते। नाम किमपि प्रातिपदिकमस्ति ईकारान्तम् अथवा ईदन्तम्, उदाहरणे तत् प्रातिपदिकं द्रष्टव्यमस्ति। अन्यदेव प्रातिपदिकम् एकं वर्तते ऊकारान्तम् अर्थात् ऊदन्तं। तत्सम्बद्धम् उदाहरणमपि अचिरेण द्रक्ष्यते। तत्र लुक् जातः, विभक्तेः लुक् जातः नाम सप्तम्याः लुक् जातः। तर्हि लुकः अनन्तरं या प्रकृतिः अवशिष्टा, पुनः अवधानेन शृण्वन्तु, सप्तम्याः लुकः अनन्तरं या प्रकृतिः अवशिष्टा तया प्रकृत्या एव तत्र सप्तम्याः अर्थः अपि द्योत्यमानः स्यात्। नाम सः अर्थः तत्र सप्तम्याः अर्थः तत्र विद्यमानः स्यात्। अतः तादृशे सप्तम्यर्थे गम्यमाने यत्र सप्तम्याः लुक् जातः भवति
तत्रापि विद्यमानस्य ईदन्तस्य सप्तम्यर्थाविधायिनः ईदन्तस्य सप्तम्यर्थाविधायिनः ऊदन्तस्य च प्रगृह्यत्वं स्यात्, प्रगृह्यसंज्ञा स्यात्। तदेव अग्रे कथयति। तथा च सप्तम्यर्थे पर्यवसन्नौ ईदूदन्तौ शब्दौ प्रगृह्यौ स्तः इत्यक्षरार्थः। नाम ईदुतौ च सप्तम्यर्थे इति सूत्रे विद्यमानानाम् अक्षराणाम् अक्षरैः निर्मितानां पदानाम् अयम् अर्थः इत्यर्थः। अयमेव विषयः मूले उक्तः। किं? सप्तम्यर्थे पर्यवसन्नम् अर्थात् सप्तम्यर्थे स्थितम् अथवा सप्तम्यर्थे स्थिरं यद् वर्तते, किम्? ईदन्तम् ऊदन्तं च, नाम ईकारान्तः सः शब्दः अथवा ऊकारान्तः सः शब्दः, तथा सप्तमी विहिता अपि, परन्तु तस्याः लुक् जातः, परन्तु लुकः अनन्तरमपि तत्र सप्तम्याः अर्थः तिष्ठत्येव, प्रत्ययलक्षणत्वेन वा अथवा भिन्नप्रकारेण वा तत्र सप्तम्याः अर्थः अस्ति एव। तादृशम् ईकारान्तं तादृशं वा ऊकारान्तम् अत्र अपेक्षितं वर्तते, तस्य च प्रगृह्यसंज्ञा भवति इति सूत्रस्य भवति अर्थः अस्य। सम्यक्। तत्र अग्रे कथयति व्याख्याता। फलितमाह सप्तम्यर्थ इत्यादिना, नाम फलितं पठितमेव अस्माभिः, उदाहरणं पठितमेव। इदानीम् एकमेकम् उदाहरणं द्रष्टव्यमस्ति, तावदेव। आदौ ईदन्तस्य उदाहरणं द्रष्टव्यं, ततः परम् ऊदन्तस्यापि उदाहरणं द्रष्टव्यम् इत्यर्थः। समीचीनं। तर्हि तत्र ईदन्तस्य उदाहरणम् आदौ दीयते। किं? सोमो गौरी अधिश्रितः इति। भाष्ये इदम् उदाहरणं दत्तमस्ति, तद्वदेव अत्रापि स्वीकृतं वर्तते। वस्तुतः इदम् उदाहरणं वेदात् स्वीकृतम् अस्ति। वेदे, तत्रापि ऋग्वेदे नवमस्य मण्डलस्य 12 सूक्तस्य 3 मन्त्रं यदि पश्यामः, तस्य मन्त्रस्य कश्चन भागः एषः, सोमो गौरी अधिश्रितः। सम्यक्। यः सोमः अस्ति सः सोमः गौर्याम् अधिश्रितः इति सूत्रस्य सामान्येन अर्थः अत्र चिन्तयितुं शक्यते। एवं खलु? यद्यपि विशेषार्थाय तु वेदे इदं पठितमिति कृत्वा वेदे अस्य अर्थस्य इतोपि विशिष्टः अर्थः द्रष्टुं शक्यते अस्य उदाहरणस्य, परन्तु सद्यः तु अत्र अधिश्रितशब्दस्य तत्र आश्रित इति अर्थः स्वीकर्तुं शक्यते। सोमः यः अस्ति सः गौरी आश्रितः अस्ति। तर्हि गौरी इति एकं पदं वर्तते। कोऽर्थः? गौरी आश्रितः। कथं वाक्यसङ्गतिरेव न जायते यदि लौकिकसंस्कृतदृष्टिं कृत्वा अस्य उदाहरणस्य अर्थं कर्तुं गच्छामः। वाक्यसङ्गतिरेव न जायते। सोमः गौरी अधिश्रितः। गौरी चेत् तर्हि अधिश्रिता इति भवेत्, सोमः चेत् अधिश्रितः इति भवेत्। तर्हि गौरी इत्यस्य अन्वयः कुत्र इति चेत् अत्र गौरी इत्यस्य अर्थः कः वर्तते? गौर्याम् इति अर्थः वर्तते। कथमयम् अर्थः इति चेत् अत्र सप्तमी भवति, तस्याश्च लुक् क्रियते। तदेव व्याख्याता कथयति अग्रे। गौर्याम् अधिश्रितः नाम सोमः यः वर्तते अर्थात् चन्द्रः, सः गौर्यां, गौरीशब्दस्यापि तत्र पृथिव्यादयः भिन्नाः अर्थाः वेदे वर्तन्ते यदि वयं निरुक्तादीन् ग्रन्थानपि पश्यामः। सम्यक्। चन्द्रः यः वर्तते सः गौर्याम् अर्थात् पृथिव्याम् अधिश्रितः अर्थात् आश्रितः वर्तते इति अर्थः उदाहरणस्य। परन्तु गौर्याम् इति न श्रूयते खलु, गौरी इति श्रूयते खलु इति चेत् तत्र उच्यते अग्रे सुपां सुलुक् इति सप्तम्याः लुक्। एतच्च सूत्रम् अस्माभिः शे इति सूत्रपठनवेलायां पठितम्। अस्य अर्थः अपि सामान्येन ज्ञातः।
कथं समग्रं सूत्रं? सुपां सुलुक्पूर्वसवर्णाच्छेयाडाड्याया जालः इति। एतेन सूत्रेण सप्तम्याः लुक् भवति। नाम गौरी इत्यस्मात् सप्तमी या भवति, का विहिता भवति? सप्तमी नाम का? ङि ओस् सुप् इति सप्तमी। तत्र एकवचने ङि इति प्रत्ययो भवति। तर्हि तत्र उच्यते सुपां सुलुक् इति सप्तम्याः लुक् कृतः तेन, वैदिकः विषयः एषः इति कृत्वा। इदानीं पश्यन्तु, अत्र लुकः अनन्तरमपि सप्तम्याः अर्थः विद्यमानः भवति। कुतः? प्रत्ययलोपे प्रत्ययलक्षणम्, एवं खलु? ततः किं भवति? ईदूतौ च सप्तम्यर्थे, नाम ईदन्तम् ऊदन्तं च यत् सप्तम्यर्थे पर्यवसन्नं नाम यत् सप्तम्यर्थे तत्र दृढतया स्थिरं वर्तते, अथवा सप्तम्याः अर्थस्य अपायः लुकः अनन्तरमपि यस्मात् ईकारान्तान् न भवति प्रत्ययलक्षणादिना, तादृशम् ईकारान्तम् अत्र लब्धं वर्तते। अतः अस्य ईदूतौ च सप्तम्यर्थे इत्यनेन सूत्रेण तत्र प्रगृह्यसंज्ञा भवति। प्रगृह्यसंज्ञा भवति चेत् ततः परतः यदि अच् भवति, अधिष्ठितः इत्यस्य अकारः अच् रूपः परतः अस्त्येव, अतः गौरी अधिष्ठितः इत्यत्र प्लुतप्रगृह्य अचिनित्यम् इत्यनेन नित्यं प्रकृतिभावः भवति, सन्धिकार्यं न भवति। अन्यथा प्रगृह्यसंज्ञायाः अभावे प्रकृतिभावोऽपि न भवति स्म। प्रकृतिभावाभावे यणादीनि कार्याणि अनिष्टानि प्रवर्तन्ते स्म। गौर्यधिष्ठितः इति अनिष्टः प्रयोगः लभ्यते स्म। न च वेदे इत्थमिदं पठितं, वेदे तु गौरी अधिष्ठितः। अतः पश्यन्तु, अस्माकं सूत्रकारः महान् वैदिकः आसीत्। वेदस्य शब्देषु अपि तस्य महती सूक्ष्मेक्षिका। अत एव वेदस्य युक्तः अर्थः यदि ज्ञातव्यः, कुत्र विभक्तेः लोपः, कुत्र व्यत्ययः, कुत्र अतिरिक्तायाः विभक्तेः अपेक्षा इति एतदर्थं सर्वम् अपि यदि अस्माभिः एतत् सर्वमपि ज्ञातव्यं, तर्हि व्याकरणं नूनमेव अध्येतव्यं भवति। एवं तर्हि तत्र कथितवान् सुपां सुलुक् इति सप्तम्याः लुक् प्रगृह्यत्वे प्रकृतिभावान्नयण्, नाम प्रगृह्यत्वे सति अत्र प्रकृतिभावः भवति, यण् न भवति इति उक्तमेव। सम्यक् एकम् उदाहरणं सिद्धम् ईकारान्तस्य। ऊकारान्तस्य अग्रे कथयिष्यते, परन्तु ततः पूर्वम् अन्यं विचारम् एकं कथयति। यद्यपि मूले सः विचारः नास्ति, तथापि कथयति। परन्तु एतत् सम्बद्धः एव अयम् अग्रिमः विचारः वर्तते। किं कथयति वातप्रमी इत्यादि सप्तम्यन्तन्तु नात्रोदाहरणम् इति। पश्यन्तु, एकः शब्दः अस्माभिः शब्दाधिकारप्रकरणे पठिष्यते। वातप्रमी ईकारान्तः सः शब्दः, तस्य सप्तम्याः विभक्तेः एकवचने वातप्रमी इति रूपं भवति। न च तत्र विभक्तेः लुक् अयं विशेषः। तत्र पुल्लिङ्गे सः शब्दः भवति वातप्रमी, ततः ङि प्रत्ययः भवति, तस्य इ अवशिष्यते। पुनः तत्र सवर्णदीर्घः एव भवति। वातप्रमी इ मेलनेन वातप्रमी इति सप्तमी विभक्तेः एकवचनं भवति। सम्यक्। तद्विषये कथयति, नाम वातप्रमी इति यः शब्दः वर्तते, इति यत् पदं वर्तते सप्तम्यन्तं, तत्तु अत्र उदाहरणं न भवति। कुतः न भवति तत् कथयति। तत्र सप्तम्याः लुप्तत्वाभावेन, नाम तत्र सप्तमी न लुप्ता वर्तते, तत्र तु सप्तमी अस्ति एव।
सुपांसुलुक् इत्यादि प्रवृत्तिः नास्ति। यद्यपि तत्र सप्तम्याः लुकः अनन्तरमपि वातप्रमी इत्येव अवशिष्यते स्म, परन्तु सप्तम्याः लुग् विधानमेव नास्ति तत्र। तत्र वातप्रमी इ इति सवर्णदीर्घेन वातप्रमी इत्येव लभ्यते। सम्यक् पुल्लिङ्गे तदुदाहरणम् इत्युक्तमेव। तत्र लिङ्गान्तरमपि अस्ति वा न वा इति अग्रे शब्दाधिकारे एव स्पष्टः भविष्यति विषयः। अथ अत्र तु सप्तम्याः लुगेव न जातः वर्तते, सप्तमी तु अत्र अस्ति एव। अतः सप्तमी अत्र श्रूयमाणा वर्तते, नाम प्रत्ययरूपेण वर्तमाना वर्तते इति कृत्वा प्रकृते ईदुतौ च सप्तम्यर्थे इत्यस्य सूत्रस्य प्रवृत्तिः न अर्हति भवितुम् इति। सम्यक्। तर्हि भवन्तः वदेयुः, किं भोः मामकी इत्यत्रापि एवमेव साधयतु, क्षन्तव्य गौरी इत्यत्रापि सप्तमीविभक्तिः साधयितुं शक्यते खलु। गौरी इति मूलशब्दः, इ ङि इति प्रत्ययः, तस्य इ इति अवशिष्यते, गौरी इ गौरी, परन्तु न स्त्रीलिङ्गे सा व्यवस्था नास्ति। स्त्रीलिङ्गे तत्र आमादयः भवन्ति मध्ये, अथ गौर्याम् इत्येव सप्तम्यां रूपं भवति। पुल्लिङ्गे तु आमादयः न भवन्ति इति कृत्वा वातप्रमी इत्येव भवति। स च भेदः शब्दाधिकारे अनुपदमेव स्पष्टतां यास्यति। समीचीनम्, उत्तमम्। अतः प्रसङ्गानुरोधेन अयमपि विचारः स्पष्टतयै अत्र महोदयेन स्थापितः। अतः वातप्रमी इत्यस्मादग्रे यदि अ इति अस्ति, वातप्रमी अत्र अस्ति इति यदि वाक्यं कथयामः, तर्हि तत्र न तु प्रगृह्यसंज्ञा अस्ति, न च प्रकृतिभावः एव अस्ति। अतः यण् कर्तुं शक्यते, वातप्रम्यत्र अस्ति इत्यादि वक्तुं शक्यते। गौर्यधिष्ठित इति तु वक्तुं न शक्यते। कुतः? प्रगृह्यत्वात् प्रकृतिभावात् बाधः। सम्यक्, अस्तु। एतावता ईकारान्तस्य एकम् उदाहरणं दृष्टम्। एवम् इदानीम् अग्रिमं यद् उदाहरणं प्रस्तूयमानं वर्तते तत् ईकारान्तस्यापि अस्ति, ऊकारान्तस्यापि अस्ति। पश्यन्तु किम् उक्तं मूले, उदाहरणं किं दत्तं, मामकी तनु इत्युदाहरणं प्रदत्तम्। अर्थः कः? मामक्यां तन्वाम् इत्यर्थः, नाम मम या सा मामकी, तव ममकावेकवचने इति सूत्रपठनवेलायाम् अग्रे स्पष्टीभविष्यति विषयः शब्दाधिकारे। समीचीनम्। एवञ्च तत्र उच्यते मामकी इति ईकारान्तस्य सप्तमीविभक्तौ एकवचने मामक्याम् इति रूपं भवति। एवं तनु इति ऊकारान्तः यः शब्दः स्त्रीलिङ्गे, तस्य एकवचने सप्तम्याम् एकवचने तन्वाम् इति रूपं भवति। अतः मामकी तनु इति इत्यस्य वस्तुतः अर्थः कः? मामक्यां तन्वाम् इत्यर्थः। अत्रापि कथयति, अत्रापि सुवां सुलुक् इति सप्तम्याः लुक्, नाम मामकी इत्यस्मात् ङी आगच्छति, तस्य अपि सुवां सुलुक् पूर्वसवर्णात् छेयाडाड्याजालः इत्यनेन लोपः अथवा लुक्। तनु इत्यस्मादपि सप्तमीविभक्तिः आगच्छति, सुवां सुलुक् पूर्वसवर्णात् छेयाडाड्याजालः इत्यनेन सूत्रेण लुक्। मामकी तनु इत्येव अवशिष्यते। समीचीनं। तत्र कथयति, वैदिकमिदम् उदाहरणं कुतः अत्र उपात्तम्, अथवा इदं गौरी अधिष्ठितः अथवा मामकी तनुम् इति उदाहरणमत्र कुतः उपात्तम् इति चेत् तदेव तत्र कारणं कथयति। प्रगृह्येभ्यः परतः, नाम प्रगृह्यसंज्ञा येषाम् उच्यते इति शब्दप्रयोगस्य पदकारैः नियमितत्वात् पदपाठे मामकी इति तनु इति इत्यत्र प्रगृह्यत्वफलं बोध्यम् इति।
नाम वेदमन्त्रांशः एषः कः मामकी तनु एवमेव गतसूत्रे अपि गौरी अधिष्ठितः तर्हि पदकाराः यदा पदविभागं करिष्यन्ति वेदे यैः पदपाठः वेदमन्त्राणां लिख्यते ते तु प्रतिपदम् इति इति पठन्ति यथा गौरी अधिष्ठितः सोमो गौरी अधिष्ठितः इति लेखनीयं यदि तैः तर्हि सोमः इति गौरी इति अधिष्ठितः इति एवं रीत्या पठन्ति ते सः तु इति शब्दः अनार्षः अतः तस्मिन् इति शब्दे परतः अपि प्रगृह्यत्वमेव भवतु सन्धिकार्यं न भवतु इति एतदर्थम् एते तत्र इमानि वैदिकानि उदाहरणानि अत्र स्वीकृतानि वर्तन्ते वस्तुतः ईदुतौ च सप्तम्यर्थे इति उदाहरणानि दृष्ट्वा ज्ञायते यद् एषा व्यवस्था वैदिकी एव परन्तु पदपाठः तु अवैदिकः भवति सः न भवति वैदिकः नाम वेदमन्त्राणाम् अधः पदानि विभज्य यानि पदानि लिखितानि भवन्ति तेषु पदेषु मध्ये मध्ये यत्र अग्रे इति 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 श्रूयते तत्तु सर्वम् अवैदिकं तन्न वैदिकं सम्यक् वैदिकं तु शुद्धः मन्त्रः यः अस्ति सः एव वैदिकः सम्यक् अतः अत्रापि पश्यन्तु मामकी तनु इति तर्हि मामकी इति यदा लिखति तदा स्वरे परतः नाम अचि परतः प्रगृह्यत्वे सति नाम ईदूतौ च सप्तम्यर्थे इत्यनेन प्रगृह्यसंज्ञायाम् अथवा तनु इति इत्यवस्थायाम् ईदूतौ च सप्तम्यर्थे इत्यनेन ऊदन्तस्य तनु इत्यस्य सप्तम्यर्थे विद्यमानस्य प्रगृह्यसंज्ञायां नित्यं प्रकृतिभावः भवति सन्धिकार्यं न भवति इत्यर्थः समीचीनं तदेव मूले उक्तमेव सुपांसु लुक् इति सप्तम्याः लुक् नाम द्वयोरपि उदाहरणयोः द्वयोः नाम कयोः तत्र सुपांसु लुक् पूर्वसवर्णाच्छे आडाड्याजालः इति उदाहरणे अपि च अग्रिमे च उदाहरणे अग्रिमे नाम क्षन्तव्यः गौरीशितः इत्यत्र मामकी तनु इत्यत्र च उदाहरणद्वयेपि सुवांसु लुक् इत्यनेन विभक्तेः लुक् तद् उक्तमेव अस्तु इदानीं सूत्रस्थः मुख्यः विचारः तु अधुना अग्रे आरभ्यते अग्रिमाय विचाराय किञ्चित् पूर्वापेक्षयापि अवधानम् अधिकमपेक्षितं सरलं परन्तु अवधानेन श्रोतव्यं तदा विषयः पूर्णतया निश्चप्रचं स्पष्टतां यास्यति निश्चयेन स्पष्टतां यास्यति इत्यर्थः भवतु निश्चप्रचम् इति च शब्दः समासेषु ज्ञास्यते मयूरव्यंसकादयश्च इति सूत्रपठनवेलायां भवतु नाम किं कथयति व्याख्यातारमादौ अनुसरामः ननु ईदौ तौ च सप्तम्याः इत्येव सूच्यताम् एवमेव सूत्रं भवतु भोः अर्थग्रहणं मास्तु इत्यर्थः कथयति अर्थग्रहणेन यद्भवद्भिः साधितं किं नाम सप्तम्यर्थे पर्यवसन्नम् ईदूदन्तं प्रगृह्यसंज्ञकं स्यात् इति यदुक्तम् तत्प्रकारान्तरेणापि सेत्स्यति नाम अर्थग्रहणं नास्ति चेदपि सेत्स्यति कथं तदग्रे कथयति षष्ठ्याः च अर्थद्वारा सम्बन्धो विवक्ष्यताम् षष्ठी क्व ईदूतौ च सप्तम्याः इत्येवमेव यदि सूत्रं क्रियते तर्हि सप्तम्याः इति पदे षष्ठी विभक्तिः खलु श्रूयते एवं किल अतः तया षष्ठ्या नाम सप्तम्याः इत्यस्मिन् पदे या षष्ठी विभक्तिः वर्तते तया षष्ठ्या अर्थद्वारा सम्बन्धो विवक्ष्यतां नाम अर्थमाध्यमेन सम्बन्धः तत्र वक्तव्यः तेन किं कथयति ततश्च सप्तम्यर्थे विद्यमानम् ईदुदन्तम् इत्यस्य अर्थग्रहणं विनैव लाभात् अर्थग्रहणं किमर्थं नाम अर्थग्रहणं विनैव
विनैव लाभात् कस्य नाम नाम सप्तम्यर्थे विद्यमानम् ईदूदन्तम् इत्यर्थस्य नाम अयं यः अर्थः अस्ति तस्य एतावतः अर्थस्य सूत्रे अर्थग्रहणं विना एव लाभः भवति। अतः तस्मात् लाभात् नाम एवं सूत्रार्थ लाभात् नाम प्राप्तेः नाम सप्तम्याः इत्यत्र षष्ठी विभक्तिः अस्ति तत्र अर्थद्वारा सम्बन्धः विवक्षणीयः। यतः षष्ट्याः तु बहवः अर्थाः भवन्ति, शताधिकाः अर्थाः भाष्यकारेण उक्ताः वर्तन्ते, शताधिकाः अर्थाः भवन्ति इति भाष्यकारेण उक्तं वर्तते। तत्र अयमपि एकः अर्थः भवतु नाम अर्थद्वारा सम्बन्धः तत्र विवक्षणीयः षष्ठ्या एव। षष्ठ्या तु अस्माभिः सम्बन्धषष्ठ्या तु अस्माभिः बहूनि कार्याणि शास्त्रे साध्यन्ते, तर्हि सम्बन्धषष्ठ्या अत्र इदमपि एकं कार्यं सिद्धं भवतु। किं यत् सप्तम्यर्थे विद्यमानम् ईदूदन्तम् इति। तर्हि तत्र अर्थग्रहणं विना एव अपेक्षितः अर्थः लभ्यते। नाम सूत्रे सप्तम्यर्थे इत्युक्तं खलु, अर्थग्रहणं विना एव षष्ठ्याः सम्बन्धत्वात् एव अपेक्षितसूत्रार्थः लभ्यमानः अस्त्येव खलु। अतः सूत्रे अर्थग्रहणं किमर्थम् इति पृच्छति। नाम एतावन्तम् आशयं मनसि कृत्य मूले पृच्छति किम् अर्थग्रहणं किमिति। नाम अर्थग्रहणं कुतः कृतमस्ति इत्यर्थः, किं प्रयोजनमस्य अर्थग्रहणस्य पृच्छति। अग्रे कथयति कस्मै प्रयोजनाय इत्यर्थः। कस्मै प्रयोजनाय अर्थग्रहणं कृतं वर्तते तत्र अग्रे उच्यते किमित्यव्ययं। नाम किम् इति यद् अत्र प्रयुक्तं वर्तते तद् अव्ययमपि वर्तते। प्रयोजनादीनां प्रश्नार्थे एतद् किम् इति शब्दः अव्ययत्वेनापि व्यवह्रियते। यद्यपि सर्वनामविशेषणत्वेन तु प्रयुज्यते एव, तत्र च लिङ्गभेदः अस्ति एव इति वयं जानीमः। पुल्लिङ्गे कः कौ के, स्त्रीलिङ्गे का के काः, नपुंसकलिङ्गे किं के कानि इत्यादि। सम्यक्। वृत्तौ इति समाधानमुच्यते मूले किं वृत्तौ अर्थान्तरोपसङ्क्रान्तेः मा भूत् इति। तस्य सामान्येन अर्थः उच्यते। नाम अर्थग्रहणसामर्थ्यात् व्याख्यातारं पश्यन्तु। अर्थग्रहणसामर्थ्यात् लुप्तसप्तम्यर्थमात्रे पर्यवसन्नम् इत्यर्थः विवक्षितः। नाम यत्र केवला सप्तमी लुप्ता जाता वर्तते तत्रैव प्रगृह्यसंज्ञा। ततश्च समासवृत्तौ लुप्तसप्तमीके समासे क्वचित् यत्र सप्तमी लुप्ता वर्तते ईदन्तमपि सः शब्दः वर्तते अथवा ऊदन्तम् अपि तत्प्रातिपदिकं यदि वर्तते तथापि कथयति ईदूदन्तपूर्वपदे सप्तम्यर्थम् अतिलङ्घ्य उत्तरपदार्थे प्रवृत्ते सति प्रगृह्यसंज्ञा न भवति इति। मा भूदिति माङिलुङ् सर्वलकारापवादः। वाप्यामश्वो वाप्यश्वः इति वाप्यामश्व इति विग्रहे सुप्सुपा इति। अस्तु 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 इदानीम् पश्यन्तु मित्राणि, वृत्तौ इति आरब्धवान् खलु व्याख्याता। इतः आरभ्य पश्चात् पङ्क्तीनां समन्वयनं करोमि, परन्तु ततः अपि पूर्वं यावच्छक्यम् अतीव सरलतया तत्र मूले अर्थग्रहणस्य यत् प्रयोजनमुक्तं तद् कथयामि। अतः सद्यः व्याख्यातः अपि पूर्वं मम वचस्सु किञ्चिदवधानं कुर्वन्तु, मूलं पश्यन्तः एव। यदा व्याख्या द्रष्टव्या व्याख्यासहितं यदा अस्माभिः अग्रे गन्तव्यं तदपि वक्ष्यामि। किं पठन्तः स्मः वयम्? अर्थग्रहणं किं नाम सूत्रे सप्तम्यर्थे नाम अर्थग्रहणं कुतः।
तद्व्यर्थम् इति प्रतिपादितमेव। नाम सप्तम्याः इत्यत्र, नाम ईदुतौ च सप्तम्याः इत्येव सूत्रं कर्तव्यं, तदा सप्तम्याः इत्यत्र या षष्ठी श्रूयते तया सम्बन्धषष्ठ्या एव अर्थद्वारा तत्र अपेक्षितः अर्थः वक्तुं शक्यः इत्युच्यते। यद्यपि एषापि पङ्क्तिः पूर्णतया भवतां स्पष्टतां न गता स्यात्, परन्तु सद्यः श्रोतव्यं पूर्णतया कथं षष्ठ्या अर्थद्वारा सम्बन्धं परिकल्प्य तत्र अपेक्षितस्य अर्थस्य सम्पूर्तिः भवितुम् अर्हति इति विषयस्तु महान् अस्ति। तदर्थं तु अस्माभिः अग्रे तत्र विभक्त्यर्थप्रकरणे अर्थात् कारकेषु षष्ठीप्रकरणं समग्रं सूक्ष्मेक्षिकया पठनीयं भविष्यति। ततः परम् अत्र किञ्चित् विवेकः कर्तुं शक्यते। न ततः परं तु पूर्णतया विवेकः भविष्यति। यदि षष्ठीविभक्तेः समग्रं प्रपञ्चं भवतां बुद्धौ अस्ति सामान्येनापि, तथापि भवन्तः किञ्चित् वा अत्र अर्थं गृहीतुं शक्नुवन्ति। सद्यः यदि किमपि गृहीतुं न शक्यमानम् अस्ति तर्हि तत्र इदं तु बुद्धौ स्थापयितुं शक्नुमः एव सामान्येन, यत् ईदुतौ च सप्तम्याः एतावता सूत्रेण अपि सप्तम्याः इति षष्ठीश्रवणेन अथवा षष्ठीग्रहणसामर्थ्यात् तस्याः सम्बन्धार्थसामर्थ्यात् यः सूत्रार्थः अर्थग्रहणे कृते सति कृतः वर्तते सः तद् विना अपि अर्थात् अर्थग्रहणं विना अपि प्राप्तः भवति। कः सः सूत्रार्थः? अतः प्रकृते अस्माभिः एतावन्तं विषयं आदाय अर्थग्रहणस्य चारितार्थ्यम् इदानीं पठनीयं वर्तते। पूर्वपक्षिणा यः पक्षः उत्थापितः अर्थग्रहणं नापेक्षितं तत्र च या युक्तिः प्रदर्शिता तस्याः युक्तेः निरासः अस्मिन् वाक्ये अस्ति। कस्मिन् वाक्ये? मूले पश्यन्तु। वृत्तौ अर्थान्तरोपसङ्क्रान्ते मा भूत्। नाम वृत्तौ, वृत्तिः व्याकरणे पञ्चवृत्तयः भवन्ति। ताः यद्यपि अग्रे विस्तरेण पठिष्यन्ते तथापि अधुनारभ्य एव किञ्चित् तत्र परिचयः भवतु। ये न जानन्ति ते अवश्यं लिखेयुः अथवा बुद्धिपटले लिखेयुः। कृत्तद्धितसमासैकशेषसनाद्यन्तधातुरूपाः पञ्चवृत्तयः। प्रथमा वृत्तिः कृद्वृत्तिः, द्वितीया वृत्तिः तद्धितवृत्तिः, तृतीया वृत्तिः समासवृत्तिः, चतुर्थी वृत्तिः अथवा तुरीया वृत्तिः तुरीया अर्थात् चतुर्थी तुरीया वृत्तिः एकशेषवृत्तिः, पञ्चमी वृत्तिः सनाद्यन्तधातुवृत्तिः। तेषु समासवृत्तिरपि एका वृत्तिः अस्ति। तत्र कथयति वृत्तौ अर्थात् प्रकृते समासवृत्तिः ग्राह्या। कुतः? यतः अग्रे प्रत्युदाहरणं समासप्रसङ्गस्थं वर्तते वाप्यश्वः इति। वृत्तौ अर्थान्तरोपसङ्क्रान्तेः। अन्यः अर्थः अर्थान्तरम्। अर्थान्तरस्य उपसङ्क्रान्तिः अर्थान्तरोपसङ्क्रान्तिः, अथवा अर्थान्तरस्य उपसङ्क्रमणम् अर्थान्तरोपसङ्क्रमणम्। उपसङ्क्रमणम् अत्र उपसङ्क्रान्त इति शब्देन विवक्षितं वर्तते। क्रमुधातोः क्तान्तः अयं प्रयोगः। नाम उपसङ्क्रान्ति नाम अर्थान्तरोपसङ्क्रान्ति नाम अन्यस्य अर्थस्य उपसङ्क्रमणम् इत्यर्थः। उपसङ्क्रमणं नाम अन्यस्य अर्थस्य मिश्रणम् अथवा अन्यस्य अर्थस्य प्रवेशः इति वा।
अस्मिन् अर्थे समाधानं वर्तते, न अस्मिन् वाक्ये समाधानं वर्तते, परन्तु अस्य वाक्यस्य अर्थे विशिष्टः शास्त्रार्थः अस्माभिः अत्र श्रोतव्यः वर्तते। तत्सर्वमपि अग्रिमे पाठे एव विस्तरेण सः सर्वोऽपि विषयः चर्चितः भविष्यति। सद्यः अद्यतनपाठस्य अस्माकं घण्टात्मकः कालः अपि समाप्तिं यन् वर्तते। अपि च सद्यः अस्मिन् पाठे चर्चितः यः पूर्वपक्षः सः वा अस्माकं बुद्धौ तिष्ठेत्। समाधानं तु अग्रिमे पाठे वयं विस्तरेण सरलतया च करिष्यामः। भवतु नाम। एवञ्च पाठस्यास्य अत्रैव उपसंहरणं क्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इतीत्थम् अत्सन्धिप्रकरणस्यास्य षट्षष्टितमः पाठः अथवा षड्षष्टः पाठः समाप्तिं गतः, सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।